ओम नमो भगवते वासुदेवाय नमः। ओम विश्वं विष्णुः वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूत भावनः पूतात्मा परमात्मा च मुक्तानां परमं गति अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान केशवः पुरुषोत्तमः सर्वा शर्वः शिवः स्थाणुभूतादिः निधि अव्ययः संभवो भावनो भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभू शंभु आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः वृषाकपि अमे आत्मा सर्वयोग विनिस्तृतः वसु वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद् भानु विश्वक्सेनो जनार्दनः वेदो वेदविद् अव्यंगो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहो चतुर्दंष्ट्र चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अति इंद्रियो महामायो महोत्साहो महाबलः महाबबुद्धिः महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान अमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानंदो गोविंदो गोविदांगपतिः मरीचि दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः संधाता संधिवान स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्रग्वी वाचस्पति उदारधीः अग्रणीः ग्रामणीः श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुक् सत्कर्ता सकृतः साधुः जहनु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजः तेजो द्युतिधरः प्रकाश आत्मा प्रतापनः रिद्धः स्पष्टाक्षरो मंत्रः चंद्रांशु भास्कर द्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवत्नाथः पवनः पावनो अनलः कामः कामकृत कान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखंडी नहुषो वृषः क्रोधः क्रोधकृत् कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिर्धिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वरदो वायुवाहनः
वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतु दामोदरः सहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररद्वि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः अनिर्विण्णः स्थविष्ठो अभूर्धर्म यूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जित्क्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः धर्मगुभ धर्मकृत् धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद् गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद् भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिर्नन्तात्मा महोदधिशयो अन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकांगदी गुह्यो गंभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वांगो अजितः कृष्णो दृढ़ः संकर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगति सत्तमः सुधन्वा खंडपरशुर दारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृक् व्यासो वाचस्पति अयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृत् क्षमः शांतो निष्ठा शांतिः परायणं शुभांगः शांतिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वंगः शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतः चक्षुर्नीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमित विक्रमः कालनेमि निहावीरः शौरिः शूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तः कृतागमः
अनिर्देश्यव पुरविष्णुः वीरो अनंतो धनंजयः। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहवेः। स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोता रणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो। वसुर्वसुमना हवेः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलयो अनलः। दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः। विश्वमूर्ति महार्मूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिरव्यक्तः। शतमूर्तिः शताननः एको नैकः सवः कः किं यक्तत् पद्मनुत्तमम्। लोकबन्धु लोकनाथो माधवो भक्तवत्सलः। सुवर्णो वर्णो हेमांगो वरांगः चंदनांगदी वीरः विषमः। शून्यो घृता शीर अचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यमेधा धराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांबरः। प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः। चतुर्मूर्तिः चतुर्बाहुश्च चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावः चतुर्वेद विदेक पात समावर्तो अनिवृत्तात्मा। दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभांगो लोकसारंगः सुतंतुस्तंतु वर्धनः। इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः। अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महारदो महागर्तो महाभूतो महानिधः। कुमुदः कुंदरः कुंदः पर्जन्यः पावनो अनिलः। अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधो औदुम्बरो अश्वत्थः। चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिरनघो अचिन्त्यो भयकृत् भयनाशनः। अणुबृहत्कृशः स्थूलो गुलभृन्निर्गुणो महान् अधृतः स्वधृतः। स्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत् कथितो योगी योगीशः। सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्हो अर्हः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग् भोक्ता सुखदो नैकजो अग्रजः। अनिर्विण्णः सदामर्षि लोकधिष्ठान्मद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम यूर्जित शासनः। शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः। पेशलो दक्षो दक्षिणः शमिणांवरः विद्वत्तमो वीतभयः। पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः संतो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्री जितमन्यो भयापहः। चतुर्श्रो गंभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः। जननो जंजन्मादिः भीमो भीम पराक्रमः। आधार निलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः। पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्य मन्नमन्नाद एव च।
आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरण